नमो नमः मित्राणि। तुमन्यहं दिदिक्षवो जिज्ञासवश्च समेपे छात्राः सम्बद्धाः शमिन्नामकपटले। तो मन्येऽहम् अस्माभिः पूर्वमेव विदितं विश्वस्मिन् विश्वे प्रथमं साहित्यं वेदः। वेदस्य संस्कृतभाषा रचनामूलकत्वात् प्राचीनतमा भाषा संस्कृतभाषा सर्वाष्वपि भूमण्डलभाषासु क्रियते भाषाविद्भिः वैज्ञानिकैः। तो मन्येऽहं ज्ञानविज्ञानयोः समग्रशाखासु संस्कृतसाहित्यम् अधुनापि शिखरायमाणं शोधार्थीनां कुतूहलशमनाय च गवेषणाविषयीभूतं वरीवर्ति। अतएव भगवता कृष्णद्वैपायनेनापि उक्तम् अनादिनिधनानित्या वाघसृष्टा स्वयंभुवः आदौ वेदमयि दिव्या यतः सर्वाः प्रवृत्तयः। तु तत्र लौकिकभाषायाः विकासो वेदेभ्यः सञ्जातः इति अस्माभिः सर्वैरपि पूर्वमेव विदितम्। तु तत्र अस्माभिः अधुना स्त्रीप्रत्ययानां विषये विचारः क्रियते। तु तत्र इतः पूर्वमपि अस्माभिः पाठः चालितः। तु मन्येऽहं तादृशः पाठः भवद्भिः सर्वैरपि श्रुतः। तो यदा मम ध्वनिः श्रूयते तदा एकं वारं वक्तव्यम्। आम् भवतां ध्वनिः श्रूयते। एवञ्च अन्येऽपि सन्ति येऽपि दिदिक्षवो छात्राः तेषां समेषामपि दिदिक्षूणां छात्राणां कृते भवद्भिः सूचना प्रदातव्या। यतोहि विश्वविलासवैचित्र्य प्रावीण्यनिधात्रा देवान्या वाग्विलसित सौन्दर्यम् उद्भावितमनोहमस्मि। तो तस्मादेव कारणात् अस्माभिः अधुना स्त्रीप्रत्ययप्रकरणस्य समारम्भः कृतः। तो तत्र अस्माभिः स्त्रियाम् इत्यधिकारसूत्रस्य विषये इतः पूर्वं विचारितः। अजाद्यतष्टाप इत्यस्यापि सूत्रस्य विषये विचारितः। तु तत्र सूत्रस्य विषये किम् अस्माभिः विचारितम् इति अस्माभिः अग्रे तस्य व्याख्या करिष्यते। तो विश्वस्मिन् विश्वे जनाः चाकाङ्क्षन्ते तितिक्षो जिज्ञास्वश्च ते वावच्चन्ते यत्ते पुष्पतया भाषया देदीप्यमानां पारम्पर्येण स्मर्यमाणां च संस्कृतभाषां तात्यज्यन्ते तया जाजन्यमाना जिगीषा च। यतो हि आधुनिकानां कृते अन्यापि भाषा सरला विद्यते। तु परञ्च अधुना अस्माभिः संस्कृतभाषानुरागिभिः नैव तादृशः पाठः चाल्यते यादृशस्य पाठस्य आवश्यकता काले काले वरीवर्ति भो। तु अस्माभिः तादृशः उपायः क्रियते। नूतनोऽयम् उपायो जायन्येऽहम्। त्वन्येऽहम् अस्माभिः अधुना कस्य सूत्रस्य विषये विचारः कर्तव्यः। तु अधुना अस्माभिः मन्येऽहम् ध्वनिः श्रूयते। तु आम्। तो यत्किमपि अस्माभिः शेयर् क्रियते तत्सर्वं मन्येऽहं दृश्यते। यदा दृश्यते तदा एकं वारं सूचना प्रदातव्या। आम् दृश्यते सम्यक्। तु भवतीनां समासां समेषामपि हार्दं हार्दं स्वागतं विद्यते अस्माकीनां भवतां च अस्यां कक्षायां। तो यतो अधिकारोऽयं अथ स्त्रियामिति सूत्रम् अधिकारसूत्रं विद्यते समर्थानां प्रथमाद्वा प्राग्दिव्यतो अण। तत्र द्वाशीति इति संख्याकं सूत्रं समर्थानां प्रथमाद्वा प्राग्दिव्यतो अण अश्वपत्यादिभ्यश्च गोरजात् प्रसंगो यत् इति सूत्राणि तत्र विद्यन्ते भो। तु तत्र पर्यन्तम् अस्य स्त्रियामिति अधिकारसूत्रस्य अधिकारः समागच्छति। तत्र अन्तिमं सूत्रं यूनस्तिरिति एतदु मन्ये भवद्भिः सर्वैरपि विदितम्। तो अन्येऽपि ये सन्ति दिदिक्षवो जिज्ञासवश्च छात्राः तेषामपि दिदिक्षूणां कृते भवद्भिः अधुना पुनः एकं वारं सूचना प्रदातव्या। ततश्च अस्माभिः अजाद्यतष्टाप इति सूत्रस्य विषये विचारितम्। तो तत्र किं विचारितं भो अधुना पुनः एकं वारं विवेचनं क्रियते। आम्। तो अत्र वृत्तौ किम् उल्लिखितम् अजादीनां मकारान्तस्य च वाच्यं यते स्त्रीत्वं तत्र स्यात्। तत्र उदाहरणानि प्रदत्तानि अजा एडका अश्वा चटका मूषिका बाला वश्वा होडा मन्दा विलाता इत्यादि मेधागन्धर्व सर्वण इत्यादीनि उदाहरणानि तत्र प्रदत्तानि।
तो अत्र भो विचारः कर्तव्यः तत्र परम मूले किं उल्लिखितम् इति अस्माभिः तत्र सर्वादौ विचारणीयम्। तो तत्र परम मूले लिखितम् अजादि अज प्रातिपदिकातः स्त्रीत्वविवक्षायाम् रात्यतष्टाप इति ताप्रत्यये चुटु इति तस्य संज्ञायाम् हलन्त्यम इति पस्य संज्ञायाम् अजा इति जाते अकः सवर्णे दीर्घः इति दीर्घेषु प्रत्यये शोर् हलङ्ग्यादिलोपे च कृते अजा इति रूपं सिद्ध्यति इति तत्र परम मूले उक्तम्। अत्र भो विचारणीयः खट्वा खट्वा इत्यत्र खट् धातोः कन् प्रत्यये कृते खट्वा इति भवति। खट्वा इति प्रातिपदिकातः स्त्रीत्वे द्योत्ये अजाद्यतश्टाप इति सूत्रेण किं भवति टापि। तो टाप् प्रत्यये कृते सति खट्वा सम्मेलने सति सवर्ण दीर्घे सति सुप्रत्यये सोः हलङ्ग्यादिलोपे खट्वा इति रूपस्य सिद्धिर्भवति। तो तत्र अजादिभिः स्त्रीत्वस्य विशेषणात्मैः पञ्चाजे इति परं मूले उक्तम्। यतोहि परं मूले यदा भवन्तः पश्यन्ति तो तत्र लिखितमस्ति अजादे नाम कारान्तस्य च वाच्यं यतिस्त्रीत्वं तत्र द्योत्ये टाप् स्यात् अजाद्योक्तिर्दिशोभिः पश्च बाधनाय अजा अतः खट्वा अजादिभिः स्त्रीत्वस्य विशेषणात्मनः पञ्चाजे दिगोः इति अत्र हि समासार्थ समाहारनिष्ठं स्त्रीत्वं तु अत्र अस्य विषये अस्माभिः विचार्यते भो। तो अजादिभिः स्त्रीत्वस्य विशेषणात् न इह पञ्चाजी। तत्र प्रश्नः समुदयति शङ्का च क्रियते। तो का शङ्का भवति तो शङ्का भवति यत् प्रत्ययः परश्च आम् तु अजादिभिः इत्यस्य विशेषणात् न इह पञ्चाजी। तत्र शङ्का भवति पञ्चानाम् अजानां समाहारः इति विग्रहे समाहार द्विगुसमासे पञ्चाज इति भवति। पञ्चाज शब्दः अजाद्यदन्तो अस्ति तत्र अजाद्यतश्टाप इति ताप् प्राप्नोति तत् कथं न भवति इति। आम् तु सूत्रस्य यल्लक्षणं कृतं तल्लक्षणं तु अत्रापि लगति। यदा तल्लक्षणम् अत्रापि लगति तत्रापि तस्य सूत्रस्य प्रवृत्तिकार्या पञ्चाजा इति रूपस्य सिद्धिः भवद्भिः कर्तव्या। कथं भवद्भिः असङ्गतस्य रूपस्य सिद्धिः कृता इति प्रश्नः समुदेति। तो यदा एतादृशः प्रश्नः समुदेति तदा उत्तरं प्रदातव्यं। किम् अजाद्यतश्टाप इति सूत्रे अजादीनां वाच्यं यतिस्त्रीत्वम् इति स्वीकारे अजादिभिः स्त्रीत्वं विशिष्यते। तेन किं भवति भवतु तेन अजनिष्ठ स्त्रीत्वे टाप् स्यात्। पञ्चाज इत्यत्र च यतिस्त्रीत्वं तत् अजनिष्ठं नास्ति यतोहि पञ्चाज इत्यत्र पञ्चानाम् अजानां समाहारः तु इत्यत्र यतिस्त्रीत्वम् अस्ति। तु इत्यत्र यतिस्त्रीत्वम् अस्ति तत् अचनिष्ठं नास्ति। किन्तु समासार्थः यः समाहारः तन्निष्ठं स्त्रीत्वम् अस्ति अतः अत्र टाप् न भवति। इत्येव अजादिभिः स्त्रीत्वस्य विशेषणात् नैः इत्यस्य आशयो वर्तते। तत्र परमूले यदुक्तम् अजादिभिः स्त्रीत्वस्य विशेषणात् न इह इत्यस्य आशयो विद्यतेयम्। अज एडक अश्व चटक मूषिक शब्दात् किं भवति भो तो तत्र स्त्रीत्वे अर्थे द्योत्ये जातिवाचकत्वात् जातेः अस्त्री विषयाद् इति प्राप्तं गिशं प्रबाध्य अजाद्यतश्टाप इति टापि श्रवणदीर्घेषु प्रत्ययेषु लोपे च कृते अजा अडक अजा एडक अश्व चटक मूषिका इत्यादीनि रूपाणि सिद्ध्यन्ति। पुनश्च बालावश्या होड़ा मंदा विलाता। तो अत्र बालवश होड़ मंद विलात इत्येतेभ्यः शब्देभ्यः स्त्रीत्वे अर्थे द्योत्ये किं भवति व्यश् प्रथमे इति सूत्रेण गिप् प्रत्ययस्य प्राप्तिर्भवति। तु तं प्रबाध्य गिप् प्रत्ययं प्रबाध्य जाद्यतश्टाप इति सूत्रेण टापि कृते अनुबन्धलोपे श्रवण दीर्घेषु प्रत्ययेषु लङ्घ्यादिलोपे च बालावश्या होड़ा मंदा विलाता इत्यादीनि रूपाणि सिद्ध्यन्ति। पुनश्च तत्र परम मूल्य किमुक्तं भो परम मूलं भवद्भिः द्रष्टव्यम्। तो तत्र होड़ा मंदा विलाता मेधा गंगा शर्वा। तो तत्र सिद्धांत कौमुदीनुसारं यदा सिद्धांत कौमुद्यां भवद्भिः दृश्यते तो तत्र सिद्धांत कौमुद्याः परम मूल्ये लिखितमस्ति अत्र हि समासार्थ समाहारनिष्ठं स्त्रीत्वम् इति परम मूल्ये उक्तं तस्य आशयः अस्माभिः विस्फोरितः। तो अधुना संभस्त्राजिनः षण्पिण्डेभ्यः फलात्
इत्यत्र संफला भस्त्रफला ज्ञापोः इति ह्रस्वः इति उक्तम्। तो तत्र संफलाख्यस्य विग्रहः कथं भूतः? तो समृद्धानि फलानि यस्याः इति विग्रहे समासे संफलप्रातिपदिकात् पाक्कर्ण इत्यादिना प्राप्तं गृशं प्रबाध्य शम्भस्तादिना षड्पिण्डेभ्यः फलात् इति वार्तिकेन टापि अनुबन्धलोपे सवर्णदीर्घेषु प्रत्ययेषु हलङ्ग्यादिलोपे च संफला इति रूपस्य सिद्धिर्भवति। भस्त्रफला इत्यत्र किं भवति? भस्त्राय फलानि यस्याः इति बहुव्रीहि समासः। समासे ज्ञापोः इति भस्त्रा इत्यस्य हर्षे भस्त्रफल इत्यस्मात् पाक्कर्ण पर्ण पुष्प फलमूल वालोत्तरपदाच्च इत्यसूत्रेण प्राप्तं यः गिष् प्रत्ययः तं गिष् प्रत्ययं प्रबाध्य शम्भस्त्रादिन षड्पिण्डेभ्यः फलात् इति सूत्रेण किं भवति? टाप् भवति। टाप् कृते सति अनुबन्धलोपे आकाशवाणी दीर्घ इति दीर्घे स्वादिकार्य रूपं भवति। अन्यथा पाक कर्ण पर्ण पुष्प फलमूल वालोत्तरपदाच्च इति सूत्रेण गिष् प्रत्ययस्य प्राप्तिः आसीत्। सम्यक्। तो यदा मम ध्वनिः श्रूयते तदा एकं वारं सूचना प्रदातव्या। भवतां ध्वनिः समागच्छति। तो अनेन भवतां समेषां कृते सौकर्यं भविष्यति, अस्माकीनां कृतेपि सौकर्यं भविष्यति। सम्यक्। तो ततश्च अग्रिमं सूत्रं विद्यते उभितश्च। तो तत्र सूत्रस्य वृत्तौ किं लिखितं? तो तत्र उभितन्तात् प्रातिपदिकात् स्त्रियां गिप्स्यात् भवति भवन्ति पचन्ति देव्यन्ति उपनाम प्रत्याहारो रिल्रि। तो यत्संज्ञक। तो तत्र किं भवति? तो उभितन्तात् प्रातिपदिकात् स्त्रियां गिप् प्रत्ययो भवति। तत्र उदाहरणत्वेन किं प्रदत्तं? तो तत्र उदाहरणत्वेन भवति इति प्रदत्तं। तो भवति इति शब्दस्य सिद्धिः कथं भवति इति अस्माभिः तत्र आदौ विचारणीयं भो। भवति इति शब्दस्य सिद्धिः कथं भवति? तो इतः पूर्वं षट्पुष्पा इत्यादीनां शब्दानां सिद्धिः अस्माभिः कृता। तो भवति इति शब्दस्य सिद्धिः भवत भातेर्णवतु। भातेर्णवतु इति सूत्रेण णवतु प्रत्ययो भवति। डित्वात् त्रिसंज्ञकस्य लोपो भवति। सम्मेलने सति डवतु अवतु तु अवत तु भावत। भ इत्यत्र हलन्त भावत इति सम्मेलने भवति। तु भवत प्रातिपदिकात् स्त्रीत्वे द्योते उगितश्च इति सूत्रेण गिक्तत्वे अनुबन्धलोपे सत्वन्तत्वाभावात् शप्शनोः इति सर्वनामस्थानत्वाभावात् च उगितचां सर्वनामस्थाने धातोः इति च नुम्ना भवति। ततश्च भवति इति स्थितौ किं भवति? भवति इति भवति सुप्रत्यये हलङ्ग्यादि लोपे रूपं भवति। अत्र इति नैव इति एतादृशी शङ्का नैव कर्तव्या यदत्र शप्शनोः इति सूत्रेण कथं नैव नुमागमः? तु सर्वनामस्थानत्वाभावाच्च उगितचाम सर्वनामस्थाने धातुः इति सूत्रेण अत्र नुम् न भवति। एवञ्च शत्रन्तत्वाभावात् शप्शनोः इति सूत्रेण नुम् न भवति। यतो हि यदा अस्माभिः उगितश्च इति सूत्रेण गिप् प्रत्ययो क्रियते तो अनुबन्धलोपे सति सत्रन्तत्वस्य अभावो दृश्यते। तो तेन शप्शनोः इति सूत्रेण गिप् प्रत्ययो न भवति। शप्शनोः इति सूत्रेण नुमागमो न भवति। तथा च सर्वनामस्थानत्वाभावात् उगितचां सर्वनामस्थाने धातोः इति सूत्रेण नुमागमोऽपि न भवति। भवति इति शब्दस्य भवति इति रूपस्य वा सिद्धिः संजायते। पुनश्च पचन्ति इति तु क्षत्रिय प्रत्ययान्तात् पचत् शब्दात् स्त्रीत्वे त्वेदुक्ते उगितश्च इति सूत्रेण गिप् प्रत्ययो भवति। लशक् पतद्धिते अतद्धिते तत्थितवर्ग प्रत्ययाद्याः लशकवर्गाः इतः स्युः। तु लशक् पतद्धिते इति सूत्रेण गस्य संज्ञा हलन्तम् इति सूत्रेण पकारस्य संज्ञा उत्पचत् इति स्थिते। विदुषोऽन्त्यात् परः चाम्परे यु मिदुचो अन्त्यात् परः इति सूत्रेण किं भवति? इति सहकारेण शप्शनोः नित्यम् इति सूत्रेण तकारात् पूर्वं नुमि भवति। अचां मध्ये यो अन्त्यः तस्मात् परः तस्यैव अन्त्यावयवो मिति भवति। तु शप्शनोः नित्यम् इति सूत्रेण तकारात् पूर्वं तु पचत् इत्यत्र तकारात् पूर्वं किं भवति? पचत् इत्यत्र तकारात् पूर्वं नुम् प्रत्ययो भवति। अनुबन्धलोपेषु प्रत्ययेषु हलङ्ग्यादिलोपे पचन्ति इति।
अनेन प्रकारेण पचन्ति इत्यस्यापि शब्दस्य सिद्धिर्भवति। तो भाते ढवतु इति सूत्रेण ढवतु प्रत्ययः भवति इत्यत्र। पुनश्च अग्रिमं सूत्रम् उभयोर्भिः सर्वैरपि तावत् अवलोकनीयम् अतीव ख्यातिख्यातं सूत्रं सर्वत्रापि व्याकरणशास्त्रे प्रसिद्धं सूत्रम् अतीव लम्बायमानं सूत्रं च विद्यते सूत्रमिदम्। किञ्च तत्सूत्रं तु तत्सूत्रं तिग्धाणय द्वयसज तद्मै मात्र च तयप ठठ्ठैकपरपः। सम्यक् इमं ध्वनिः यदा श्रूयते तदा एकं वारं भवद्भिः वक्तव्यमां भवतां ध्वनिः श्रूयते। सम्यक् यदा नैव श्रूयते अथवा अवगमने कश्चन क्लेशोऽनुभूयते तदापि वक्तव्यम्। आं भवतां ध्वनिः नैव श्रूयते तथा च अवगमने अस्माभिः क्लेशोऽनुभूयते। सम्यक् अवगमने यदा कश्चन क्लेशो विद्यते तदा वक्तव्यम्। आम् अस्माभिः अवगमने क्लेशः अवगम्यते। तो भवद्भिः पुनरपि व्याख्यानं कर्तव्यम्। अथवा कुत्रचित् स्थले यदा क्लेशोऽनुभूयते तदापि वक्तव्यम्। आम् अत्र स्थले क्लेशो विद्यते। तो अत्र किं भवति भो अनुपसर्जनम्। अनुपसर्जनं नाम अप्रधानं यत् इदादि तदन्तं यददन्तं प्रातिपदिकं ततः श्रियां गिप् प्रत्ययो भवति। किं भवति गिप् प्रत्ययो भवति। उदाहरणं किं प्रदत्तं तो उदाहरणत्वेन कुरुचरी नघट नदी देवट देवी शौपर्णी ऐन्द्री औक्षी उरुध्वसी उत्तक्मी उर्मात्रे पंचतई आक्षिकी लावणिकी यादृशी इत्परि इत्यादीनि उदाहरणानि अत्र प्रदत्तानि। तत्र टित् प्रत्ययः सति किं भवति तु तत्र यदा तु तत्र कुरुचर इति शब्दात् किं भो कुरुचरट कुरुचर प्लस ट चरेष्ट इति सूत्रेण ट प्रत्ययो भवति। तु कुरुचर ट तु कुरुचर प्लस गिप् कुरुचरी नदट इत्यत्र टकारस्य हलन्तम् इति सूत्रेण संज्ञायां देवत इत्यत्र टकारस्य हलन्तम् इति सूत्रेण संज्ञायां किं भवति तु तत्र नदट इत्यत्र देवट इत्यत्र गिप् प्रत्यये नदी देवी इति शब्दस्य सिद्धिः भवति। सुपर्णी इत्यत्र किं भवति सुपर्णी शब्दात् ढक् प्रत्ययो भवति। तस्य स्थाने एय आदेशो भवति। आनेयः कटकटिकां प्रत्ययादीनां ततश्च ढक् सुपर्णी एय आदिवृद्धौ सति सौपर्णी इति भवति। तु अत्र अनुपसर्जनं व्यक्तिरादि तु तदन्तं यद् अदन्तं तु तदन्तं यद् अदन्तं प्रातिपदिकं किं सौपर्णीय इति भवति। तस्मात् सौपर्णीय शब्दात् किं भवति तु तस्मात् सौपर्णीय शब्दात् गिप् प्रत्ययो भवति। तेन सौपर्णीय इति शब्दस्य सिद्धिर्भवति। ततश्च अण् प्रत्ययः सति इन्द्र इन्द्र शब्दात् तदस्य देवता इति सूत्रेण अण् प्रत्ययो भवति। इन्द्र अण् ततश्च किं भवति भवद्भिरेव वक्तव्यं तु इन्द्रः देवता स्यात् इत्यर्थे अण् प्रत्यये आदिवृद्धौ तत्र आदिवृद्धिः क्रियते। तु किं भवति आदिवृद्धौ भत्वाद अलोपे ऐन्द्र इत्यस्मात् टिड्ढाय द्वयसज है न तु किं भवति टिड्ढाणय द्वयसज तदनै मात्र च तयोः ठक्ठै कै परपः इति सूत्रेण गिप् प्रत्यये अनुबन्धलोपे भसंज्ञायां विस्यति च इति अलोपे स्वादिकार्ये च ऐन्द्र इति। औषि इत्यत्र किं भवति उत्सम् अश्येयम् इत्यर्थे औषादिभ्यो इति आदिवृद्धिः भत्वादलोपः औष शब्दात् टिड्ढाणे देशजदत्ने मात्र च ठक्ठैकर्पः इति गिपे अनुबन्धलोपे औत्सै इति स्थिते यचुगम् इति भसंज्ञा यस्येति च इति अलोपः औषै सम्मेलने सति औत्सि श्रोर्हलङ्ग्यादिलोपो भवति। उरुद्वेषे इत्यत्र उरुदत्ने इत्यत्र उरुमात्रे इत्यत्र उरुप्रमाणमस्या इत्यर्थे प्रमाणे द्वयसहितत्वे मात्र च इति उरुशब्दात् सचि दत्नै मात्र च प्रत्यये अनुबन्धलोपे प्रातिपदिकत्वात् शुकोलुके उरुद्वेष उरुदत्न उरुमात्र इत्यस्मात् टिड्ढाणे द्वयसहितत्वे मात्र च ठक्ठैकर्पः इति सूत्रेण किं भवति
गिब् प्रत्यय भवति गिब् प्रत्ययो भवति अनुबन्धलोपे सति भत्वादलोपेषु प्रत्ययेषु हलङ्ग्यादिलोपे च रूपाणि सिद्ध्यन्ति पञ्चत इत्यत्र पञ्च अवयवाः अस्या इत्यर्थे संख्यायाः अवयवे त्यप इति सूत्रेण त्यपि प्रत्ययो प्रातिपदिकत्वात् शुकोलुके न लोपः प्रातिपदिकान्तस्य इति न लोपे पञ्चत इत्यस्मात् टिड्ढाणे इति प्रकृतिसूत्रेण जिब् प्रत्यय भवसंज्ञायाम् अलोपे सुप्रत्यय स्वरलङ्ग्यादिलोपे पञ्चत इति रूपम् आक्षिके इत्यत्र अक्षय दिव्यते इत्यर्थे तेन दिव्यत् खनति जयते तम् इति सूत्रेण ठग् प्रत्यये ठस्य कः इति एकादेशे कित् च इत्यादि वृद्धौ प्रातिपदिकत्वात् शुकोलुके आक्षयिक इति भत्वादलोपे आक्षिक शब्दात् टिड्ढाणे इत्यादिना गिपि यचि भम् इति भासंज्ञा यस्य चेति अलोपे आक्षिके इति सुप्रत्यय सोहलङ्ग्यादिलोपे आक्षिके इति रूपस्य सिद्धिर्भवति। ततश्च लावणिके इति तु लवणं पञ्चमस्याः इत्यर्थे लवणाठै किं सूत्रम् लवणाठै तु लवणाठै इति सूत्रेण ठै प्रत्यये ठस्य एकादेशे आदिवृत्तो भत्वादलोपे लावणिक इत्यस्मात् टिड्ढाणे द्वयसजतत्ने मात्र च ठठै कै कर्पः इति अनुबन्धलोपे भसंज्ञा यस्य इति चेत् लोपः सुप्रत्यय स्वरहलङ्ग्याभ्यो दीर्घात् इति लोपः लावणिके इति रूपस्य सिद्धिवति यादृश इत्यत्र यत् उपपदात् दृश् धातोः अत्र यत् इति उपपदं विद्यते दृश् इति धातुः विद्यते तस्मात् दृश् धातोः कै प्रत्ययो भवति केन सूत्रेण कै प्रत्ययो भवति तदादिषु दृशोऽनालोचने कै च किं सूत्रं तदादिषु दृशोऽनालोचने कै च इति सूत्रेण कै प्रत्ययो भवति आश्रवनाम्नः इति यतस्तस्य आत्वे सवर्णदीर्घे यादृश इत्यस्मात् टिड्ढाणे दशजतस्मै टिड्ढाणे दशजतस्मै मात्र च ठठै कै कर्पः इति सूत्रेण गिपि अनुबन्धलोपे भत्तात् यस्येति च इति सूत्रेण लोपेषु प्रत्ययस्वरहलङ्ग्यादिलोपे रूपं सिद्ध्यते इत्यत्र किं भवति एण् धातोः करपि तुगागमे इत्वर इति भवति अत्र हर्षत्वात् तुगागमो भवति इत्वर इति भवति तत्र प्रातिपदिक संज्ञाम् इत्यर्थोक्षां टिड्ढाणे द्वयसज इति गिप् तत्तादलोपः इत्वरि इति सुप्रत्ययेषु हलङ्ग्याभ्यो दीर्घाश्रुतस्य प्रयुक्तं हल इति सूत्रेण लोपे सति रूपं भवति चौरि इत्यत्र किं भवति तु चुराशीलमस्या इत्यर्थे छत्रादिभ्यो णः इति णः प्रत्ययाद्वृद्धौ भत्वादलोपे चौरित्यस्मात् ताच्छीलकेणेऽपि इति वार्तिकेन गिपि भत्तादलोपे सुप्रत्ययस्य स्वरहलङ्ग्यादिलोपे चौरि इति तथैव लम्बायमानं सूत्रमिदम् अधुना समाप्तम्। अधुना पुनश्च वार्तिकं समागतम्। किमस्ति वार्तिकम् इति भवद्भिः पठितव्यम्। तु मन्येहं वार्तिकं भवद्भिः सर्वैरपि तावत् सम्यक्तया दृष्टं। तु तरुण तरुणानाम् उपसंख्यानं स्त्रैणी पैंस्नि साक्तिकी याष्टिकी आढ्यं करिणी तरुणी तलुनी इत्यादीनि रूपाणि यत्र भवन्ति अत्र कथं रूपाणां सिद्धिर्जायते इत्यस्मिन् विषये अस्माभिः विचारः कर्तव्यः। तु स्त्रैणी तत्र सर्वादौ स्त्रैणी तु स्त्रैणी इत्यत्र स्त्रीषु भवा इत्यर्थे स्त्रीशब्दात् स्त्रीपुंसाभ्यां यष्णयो भवनात् इति न प्रत्यये आदिवृद्धौ प्रातिपदिकत्वात् शुपोलुके आद्यचो वृद्धोणत्वे च स्त्रैण शब्दात् नैष्णैकक क्षोस्तरुण तुलनानाम् उपसंख्यानम् अत्र यद्यपि मध्ये मध्ये नेटवर्क समस्या विद्यते विघ्नश्च समागच्छति तु नै स्नै एककक्षोस्तरुण तुलनानाम् उपसंख्यानम् इति सूत्रेण किं भवति इति सूत्रेण गिब् प्रत्ययो भवति अनुबन्धलोपे सति संज्ञायां यस्येति चेति अलोपे स्त्रैणी इति जाते सुप्रत्यय सोः हलङ्ग्यादिभ्यो दीर्घात् सूत्रस्य प्रयुक्तं हल इति लोपे रूपं सिद्ध्यति। पौंष्णी तो पौंष्णी इत्यत्र पुरुष शब्दात् स्नेह प्रत्यये प्रातिपदिक संज्ञा सुपोलुक आदिवृद्धि पौंष्ण इति इष्कोः संयोगाद्यो रन्ते च इति सूत्रेण लोपे नैस्नैकक क्षोस्तरुण तुलनानाम् उपसंख्यानमिति गिपि भत्वादि यस्येति चेत्यलोपे स्वाधिकार्ये च पौंष्णी इति
पुनश्च शाक्तिकी तु साक्तिकी इत्यत्र शक्तिशब्दात् शक्ति अष्टयोरेकक इति एकके भत्वादिलोपे कित च इति आदिवृद्धौ शाक्तिक इति स्थित्ववीक्षायां नैस्नैकक इति सूत्रेण गिम्भत्वादिलोपे स्वादिकार्ये च रूपं भवति। पुनश्च आढ्यं करणी तो आढ्योपदात् क्रिय धातोः क्षण प्रत्यय अनुबन्धलोपे योभनादेशे आधातुकत्वात् धातोः ऋकारस्य गुणैरपरत्वे उपपद समासे प्रातिपदिक संज्ञायां सुबो धातुः प्रातिपदिकयोः इति सुब्लोके अरोध्य सदजन्तस्य भूमि इति सूत्रेण भूमि आगमे कृते सति आढ्यं करन इति जाते मस्य मस्य अनुस्वार परस्वर्णयोः नस्य णत्वे आढ्यं करणे इत्यस्मात् आढ्यं करण इत्यस्मात् स्त्रीत्वर्थेन एककाख्यंस्तरुतुलनानां संख्यानम् इति किपि अनुबन्धलोपे भत्वात् यस्य इति चेति अलोपेषु प्रत्ययस्वराङ्गादिलोपे च आढ्यं करणे इति रूपं सिद्ध्यति तरुणी तलुनी च तो तरुणी इत्यत्र किं भवति तु तरुण तलुना शब्दाभ्याम् अव्ययश प्रथमे इति प्राप्तं गिपं प्रबाद्य सिद्घोरादिभ्यश्च इति गिस् प्राप्ते तदपि प्रबाद्य नैस्नैककाख्यंस्तरुतुलनानां संख्यानम् इति किपि अनुबन्धलोपे यजभमिति भसंज्ञायां यस्येति च इत्यलोपे स्वादिकार्ये च तरुणी तलुनी इति रूपत्वं सिद्ध्यति। तो अनेन प्रकारेण अस्माभिः विवेचनं कृतं। तो मन्यां कक्षायाम् अधुना अत्रैव परिसमाप्यते।